பீதாம்பரம் கரவிராஜித சங்கு சக்கரம் கௌமோதகிம் சரசிதம் கருணா சமுதிரம் ராதா சகாயமதி சுந்தர மந்தஹாசம் வாதாலயேஷ மனிஷம் ஹிருதபாவயாமி தசகம் எழுவது சுதர்சனின் சாப விமோசனமும் சங்கட சூதவதமும் அரிஷ்டவதமும் इदि वही कुलं रमति वल्लभे बल्लबा कदापि कदा पिपुरा मांबी काका वधि मां समेत्य भवता समं निशि निशि दिव्योत्सवं सुखं सुशिपुर सुशिपुरा ग्रसित वृद्धेमु बग्रेणागस्तेदा ി തസ്മ ബ്യപതി പാഹി പാഹീതി തൈ തൻ സമുഗമ്യ പശ്യതം ബവൗ സ നിരാം തധ്യ വൈദാദരീ സുദർശനധര പ്രഭോ नु सुदर्शनाम्य हम मुं क्वचित पाहस तईदुर्वाहसत्पनामताम्रदस्मीसौ सुबंजपद नय व्रजपद गोपाल मुद्दा कदा खलुशीना विहरती थयि स्त्रीजन जगारद नाग सकीलशंकूद अदे धृतमनुद्रता त्वमतमुक्त नारी जनम सुरोजित शिरोमणि अलवृते च तस्याददाह दिनेशु सगुग्रजनेहि सगवने शुलिना परम मनोभव मनोहरम रसिति रसित वेणुनाद अमृतम भवन्त अमृत पाराण दाईन विजिंत कि मुनालपन विरहिता ोजराजभृतकितिथ कष्टुष्टृष्टिमिष्ट निष्ठराद शिष्टे स्म बे वृष रूपी जगदी धृति ही मूर्ति प्रकृति प्रदान पंक्तिमाशु परिर्ण पशूना छंदसा मिधिवाप्यवंत शृंख मुगमाश्वीबियम संग्रह्यरभसाधिय भद्र रूपम दैत्य बद्रम मर्दनमदय मा सुरलोक सूर, चित्रमद्यवगवन वृषगातात सुस्तिरा जनि वृषस्तिरुभ्यां वर्तचे वृषचेदसि भूयान् मोदयित्य विनितोस्मि सुरैस्वं औषगानि परिदावत दूरं वीष्यता नहि अयिमिहोष्व विपेदि इत्यमातः सिदै सह गोपैः पुरेश ನಾರಾಯಣಾನ್ ನಮಸ್ತೆತ್ರ ಗೋವಿಂದ ನಮ ಸಂಕೀರ್ತನ ಗೋವಿ ಓಂ ನಮೋ ಭಗವದೆ ವಾಸುದೆವಾ ಹರೇ ನಮಃ ಸಪ್ತಕರ್ಶನ ಸಾಪ ಮೋಕ್ಷ ತ್ಮಿತ कदापि कानने समेत्य भवता समं निषि निषिव्यदिव्योत्सवं शुकं शुशुपुरक्रसीत् प्रजमुक्रनागस्त्यता समुन्मुखमधोल्मुखैरभिहतेऽपि तस्मिन् बला अमुञ्चति भवत्पते न्यपति पाहि पाहि तथा कलुपता भवान् समुपगम्यपस्पर्शतं पपौ च निजां तनुं समुपसात्यवैद्यातरीं सुदर्शनतरप्रभो ननु सुदर्शनाख्योऽस्म्यकं मुनिन् क्वचित् बाहसं तहि मां ग्यदुर्वाहसं गतोऽस्मित्यसौ निजपतं ययौ व्रजपतं च कोपामुता कदापि खलु सीरिनाभिहरति त्वयि स्त्रीजनैः जकारतनतानुकः सकल् बलाः मुक्तनारीजनं रुरोचितशिरोमनिं हलभृते च दिनेषु च सुकृज्जनैः सह वनेषु लीलापरं मनोभव मनोहरं रसित भवन्तममरीदृशाम् अमृतपारणातायिनं अमृतपारनातायिनं विचिन्त्य किमुना लपन् भोजराजभृतकस्त्वत कचित् कष्टदुष्टपदृष्टिररिष्टहम् निष्ठुराकृतिरभष्टुनिनाथः स्म भवदे वृषरूपी च चाग्वरोद जगदी धृतिहारी मूर्तिमेषम् भङ्क्तिमाशु परिपूणय पशूनां शन्तशामिधिमवापभवन्तं तुङ्क शङ्कमुखमाश्वमपीयन्तं मा शङ्ख गृह्य रपसात पियन्तं चित्रमद्य भगवन् वृषकातात् सुस्तिराजनि वृष्टिर्दुर्व्यां वर्तते च भृषते शति भूयान् मोदयित्य विनुतोऽसि सुरैस्वं। अंशगानि परितापत दूरं वीक्ष्यतामयि इहोक्षविपेति इत्थमात्तहसितैस्स ह कोपैः केककस्त्वमवातपुरेश ఇది దశకం సమాప్తం సర్వత్ర సమాప్ గోవిందం గోవిందోవిందర్య అత షష్ఠీతం దశకం సుదర్శన శాపమోక్ష వర్ణనం ఇది చర్ణనం